आसीहि आस्तम् आस्त अधुना त्वं नवमकक्षायाम् असि पूर्वं त्वम् अष्टमकक्षायाम् आसीः अधुना त्वं चतुरः असि पूर्वं त्वं मूर्खः आसीः अधुना त्वं प्रवीणः असि पूर्वं त्वं मन्दः आसीः अधुना त्वं कृशः असि पूर्वं त्वं स्थूलः आसीः अधुना त्वं भारते असि पूर्वं त्वं विदेशे आसीः अधुना युवां स्वस्थौ स्तः पूर्वं युवां रुग्णौ आस्तम् अधुना युवां मूर्खौ स्तः पूर्वं युवां पण्डितौ आस्तम् अधुना युवां सफलौ स्तः पूर्वं युवां दुर्बलौ आस्तम् अधुना युवां धीरौ स्तः पूर्वं युवां भीतौ आस्तम् अधुना युवां युवकौ स्तः पूर्वं युवां बालौ आस्तम् अधुना यूयम् अध्यापकाः स्त पूर्वं यूयं छात्राः आस्त अधुना यूयं सरलाः स्त पूर्वं यूयम् उत्तण्डाः आस्त अधुना यूयम् आचार्याः स्त पूर्वं यूयं शिक्षकाः आस्त अधुना यूयं बालकाः स्त पूर्वं यूयं शिशवः आस्त अधुना यूयं देहलीनगरे स्त पूर्वं यूयं वाराणसीनगरे आस्त। ॐ तत्सत्।